पद्माकरं दिनकरो विकचीकरोति चन्द्रो विकासयति कैरवचक्रवालम्। नाभ्यर्थितो जलधरोऽपि जलं ददाति सन्तः स्वयं परहिते निहिताभियोगाः। अर्थात् सूर्यः कमलसरोवरस्य कमलानि विकासयति, चन्द्रः कुमुदपुष्पाणि विकासयति, मेघः केनापि न अभ्यर्थितः अपि जलं ददाति, सन्तः स्वयं परोपकाराय प्रवर्तन्ते।